ॐ संगच्छध्वं संवदध्वं संवो मनांसि जानतां देवाभागं यथा पूर्वे संजानाना उपासते। ॐ समानो मन्त्रः समितिः समानी समानं मनः सह चित्तमेषां समानं मन्त्रम् अभिमन्त्रयेवः समानेन वो हविषा जुहोमि। ॐ समानीव आकूतिः समाना हृदयानि वः समानमस्तु वो मनो यथा वस्सु सहासति। ॐ संगच्छध्वं संवदध्वं संवो मनांसि जानतां देवाभागं यथा पूर्वे संजानाना उपासते। ॐ समानो मन्त्रः समितिः समानी समानं मनः सह चित्तमेषां समानं मन्त्रम् अभिमन्त्रयेवः समानेन वो हविषा जुहोमि। ॐ समानीव आकूतिः समाना हृदयानि वः समानमस्तु वो मनो यथा वस्सु सहासति। ॐ संगच्छध्वं संवदध्वं संवो मनांसि जानतां देवाभागं यथा पूर्वे संजानाना उपासते। ॐ समानो मन्त्रः समितिः समानी समानं मनः सह चित्तमेषां समानं मन्त्रम् अभिमन्त्रयेवः समानेन वो हविषा जुहोमि। ॐ समानीव आकूतिः समाना हृदयानि वः समानमस्तु वो मनो यथा वस्सु सहासति। ॐ शान्तिः शान्तिः शान्तिः।